त्वं हि क्षैतवद्यशोऽग्ने मित्रो न पत्यसे। त्वं विचर्षणे श्रवो वसो पुष्टिं न वक्ष्यसि। त्वां विष्मा चर्षणयो यज्ञेभिर्गीर्भिरीलते। त्वां वाजीयात्यमृगोरजस्तो विश्वचर्षणिः। सजोषस्त्वा दिवो नरो यज्ञस्य केतुमिन्धते। यद्धस्य मानुषो जनः सुम्नायुर्जुह्वे अध्वरे। ऋधज्यस्ते सुदानवे धियामर्तः स्वसमते। भूतिषबृहतो दिवो दिशोऽम्भोदरति। समिधायस्ताहुतिं निशीतिं मर्तो न सत्। वजावन्तं सपुष्यधिक्षयमग्नेयसायुषम्। त्वेषस्ते धूमरिण्वलिविषं शुक्रादतः। सूरो न यद्युधा त्वं कृपावावकरोचसे। अधायि भिक्ष्वीड्योऽसि प्रियो नो अतिथिः। रण्वः पुरी वजूर्यः सूनर्नत्र जयाय्याः। क्रत्वा हि द्रोणे अज्यसेऽग्ने वाजीनकृत्याः। परिज्मेव स्वधागयोत्यो नः वार्यः शिशुः। त्वं जातिराग्ने पशुर्नयवसे। धामा हयत्ते अजरवना वृश्चन्ति शिक्वसः। वेषिह्यध्वरीयदामग्नेहोदारणे विशाम्। समृद्धो विश्वदेवनुषस्य हव्यमङ्गिरः। अच्छा नो मित्रमहो देवदेवानग्ने वोचः सुमतिं रोदस्योः। वीहि स्वस्तिं सुक्षितिं दिवो नृषो अह्नां दुरितातरे मतातरे मतवावसातरेम। अग्ने सक्षेण तेजा पुरुज्योतिर्नसते देवयुष्टे। यन्त्वं मित्रेण वरुणः सजोषा देवपासित्यजसामत्तमम्भाः। ईजे यज्ञेभिः समे समेभिर्वृधद्वारायाग्नये ददास। एवा जनतं यशसामजुष्कर्णां गोवर्तं नसतेन प्रतृप्तिः। सूरो न यस्य दृशतिरेभा भीमा यदेति सुजस्ताधीः। हेडस्वतः सुरुधो नायमत्तोः कुत्रादिद्रण्वो वसतिर्वनेयाः। दिग्मञ्जिते मम हिवत्वो अस्य भसदस्वो न जामसान आसा। विजेहमानः परशुर्न जिह्वान् नृभिर्न द्रावयति दारुदक्षते। स इदस्ते प्रतिघातशिष्यञ्छिसीततेजोजसो न धाराम्। चित्रध्रजतिररतिर्यो अक्तावेर्न दृढद्वा रघुपद्मजंहाः। सजीरेभो न प्रदीपस्तपुस्राः सोजिषारारपीति मित्रमाहाः। नक्तञ्जयीमरुणो ज्योतिवान्रेण मत्यो अरुणो ज्योतिवान्रेण। दिवो यस्य विधतो नवीनो दृढारुक्षवोषधीषु नोत्। ध्रजसा पद्मनायन्नारोदसी वसुनादं सुपत्नी। धायोभिर्वायो युज्येभिरर्कैर्विद्युन्नरविद्योऽस्वेभिः श्रद्धो वायो मरुतान्तदक्षर्भुर्नद्वेषोरभसानो अद्यौत्। यथा होदर्मनुषो देवता यज्ञेभिः सूनो सहसो यजासि। एवानो अद्य समना समानानुसन्नग्नवशतो यक्षि देवान्। स नो विभावा चक्षनिर्नवस्तोरग्निर्मन्दारवेद्यश्च नो दात्। विश्वायुर्यो अमृतो मर्त्येषु षड्भुद्भूतदीशर्जातवेदाः। यावो न यस्य पनयन्त्यभ्वं भासां शिवस्ते सूर्यो न शुक्रः। विययिनोत्यजरः पावकोऽस्नस्य चिच्छिस्नसत्पूर्व्याणि। भक्माहिसो न अस्य द्मसद्वा चक्रे अग्निर्जरुणात्मान्नम्। सत्त्वन्नवोर्जसनवोर्जम् धारेव जेरभृकेक्षेण। प्रेष्यन्तः। निदिक्तियो वारणमन्नमत्ति वायुर्न राष्ट्रस्येत्यक्तून्। तुर्यामयस्त आदिशामराधीरत्यो न हृदः पयतः परिकृत्। आसूर्यो न भानुमद्भिरर्कैरग्ने तदन्तरोदसी विभासा। चित्रो न यत्परितमां शक्तः सोजिषापत्मन्नौषिजो न दीयन्। त्वां हि मन्त्रतमर्कशोकैव ब्रह्महे महीनश्रोक्ष्यग्ने। इन्द्रं नत्वा तपसा देवता वायुं प्रीणन्ति राधसारुतमाः। नूनो अग्ने मृगेभिः स्वस्ति वेषीराजः पथिभिः पर्षंवाः। तासु गृणते राशि सुम्नं मदेव तदैमास्वीराः। उवेव सूनुं सहसो युवानमद्रोघवाजं हरिहरिष्ठम्। यजिन्वचित्रवीणानि प्रचेता विश्ववाराणि कुर्वारो अधृक्। देवसूनि पुर्वणीहोदर्दोणावस्तोरेरीरे यज्ञियाः। क्षामेव विश्वाभुवनानि यस्मिन् संसौभगानि दधिरे पावके। त्वं वृक्षप्रतिवसीद आसुक्रत्वा रथीरभवो वार्याणाम्। अत इनोषि विधते जीवित्वो व्यारुषजातवेदो वसूनि। यो नः सनुत्यो अभिदासदग्ने यो अन्तरो मित्रमहो मनुष्यात्। तमजरेभिर्वृषभिस्तपस्वैस्तपातमिक्षतपसातपस्वान्। यस्ते यज्ञेन समिधाय उक्थैरर्केभिः सूनो सहसो ददासत्। समर्त्येष्वमृतप्रचेदायाद्युम्नेन श्रवसा विभाति। सतत्क्रीधीषितस्तूयमग्ने स्पृधो बाधस्वसहसा सहस्वान्। यच्छस्य सेद्युभिरक्तो वचोभिस्तज्जूरस्वजरितर्घोषिमन्म। अस्यामदम् काममग्ने तपोती अस्याम रयिम्रयुवः सुवीरम्। अस्यामवाजमभिवाजयम् तोऽस्यामद्युम्नमजराजरम् ते। प्रणव्य सासहसः सूनुमच्छा यज्ञेन गातुमवयिच्छमानः। वृश्चद्वनं कृष्णयाममृषन्तम् वीतिहोतारम् दिव्यम् जिगाति। सस्वीतानस्तरम् यतूरोजनस्था अजरेभिर्नानदद्भिर्जविष्टः। यः पावकः पुरुतमः पुरूणि पृथोऽन्यग्निरनुयाति पर्वन्। विजे विश्वग्वातजूतासो अग्ने भामासुचे सुचयस्तरन्ति। विम्रक्षासो दिव्यानवग्भावनावरन्ति धृषता रुजन्ताः। ये ते शुक्रासः सुचयः सुचिष्माक्षामवदन्ति विषीतासो अश्वाः। अथ भ्रमस्तपुर्याविभाति घातयमानो अधिशानुप्रसृते। अथ जिह्वापावती प्रविष्णो घोषयुधो नासरिसृजाना। सूरस्येव प्रसीदिः क्षातिरग्ने दुर्वक्तुर्भीमोदयते वनानि। आभारुणा पार्थिवानि क्रियांसि महस्तोदस्य धृषता ददन्थ। सपाधस्वापभयासगोभिस्पृधो मनुष्यान् मनुषो निजोर्वा। सचित्रचित्रम् चितयम् तमस्मे चित्रक्षत्रचित्रतमम् वयोधाम्। चन्द्रम् रजिम् पूर्वीरम् बृहन्तम् चन्द्रचन्द्राभिर्गृणते युवस्व। मूर्धानम् दिवो रजिम् पृथिव्या वैश्वानरभृता जातमग्निम्। कविम् सम्राजमतिथिम् जनानामासन्नापात्रम् जनयन्त देवाः। नाभिम् यज्ञानाम् सदानम् रयीणामाहामभिसन्नवन्त। वैश्वानरम् रथ्यमध्वराणाम् यज्ञस्य केतुम् जनयन्त देवाः। त्वद्विप्रो जायते वाज्यग्ने त्वद्वीरासो अभिमादिषाः। वैश्वानरत्वमस्मासु धेहि वसूनि राजन् स्पृहयाय्याणि। त्वां विश्वे अमृतजायमानं शिशुं न देवा अभिसन्नवन्ते। तव क्रतुभिरमृतत्वमायजनैश्वानरयत्पित्रोरजीजेः। वैश्वानरतपदानि व्रतानि महान्यग्नेन गिरादधर्ष। यज्जायमानः पित्रोरुपस्थेविन्दः केतुं वयुनेष्वह्नाम्। वैश्वानरस्य विमितानि चक्षसा दिवो अमृतस्य केतुना। तस्येतु विश्वा भुवनाधिमूर्धनि वयाजीवरुरुवः सप्त विसृहाः। वियोरजां समीपेत सुक्रतुर्वैश्वानरो विदिवो रोचनाकविः। परियो विश्वा भुवनानि पप्रथेदब्धो गोपा अमृतस्य रक्षिता। वृक्षस्य विष्णोः अरुणस्य नूतः प्रणवोचं विदधा जातवेदसः। वैश्वानराजपतिर्नव्यसेषु च सोम इव भवते चारुरग्नये। स जायमानः परमे व्योमनिं व्रतान्यग्निर्व्रतपा रक्षत। या अन्तरिक्षमविनीत सुक्रतुर्वैश्वानरो महिनो नागमस्पृशत्। यस्तभ्राद्रोदसी मित्रो अद्भुतोऽन्तर्वावदकृणो ज्योतिषातमाः। विचर्मणीव धिषणे अवर्तयद्वैश्वानरो विश्वमधत्तवृष्ण्यम्। अपामुपस्थे महिलागृभ्णदविशो राजानमुपतस्थुर्ऋग्मियम्। आदूतो अग्निमभरद्विवस्वतो वैश्वानरं मातरिष्वा परावताः। युगे युगे विदथ्यं गृणद्भ्योऽग्ने रयिं यशसं धेहिरव्याधीम्। पव्येव राजन्नघसं समजनीतानि परिणन्दलेरसा। अस्माकमघे भगवत्सुधारयामि क्षत्रमजरं सुवीर्यम्। वयं जयेव सतिरं सहस्रिणं वैश्वानरवाजमग्नेतभूतिभिः। अदब्धेभिस्तव गोपाभिरिष्टेऽस्माकं पाहि प्रगलधसूरीन्। रक्षाजनो ददुषां सर्धो अग्ने वैश्वानरप्रचतारीस्तवानः। अहश्च कृष्णमहरर्जुनं च विवर्ते धीरजीवेद्याभिः। वैश्वानरो जायमानो न राजावादिरज्योतिषाग्निस्तमांसि। नाहं तन्तुं न विजानां योधुं नयं वयन्ति समरेतमानाः। कस्य स्वित्पुत्रैरवक्वानि परोपदात्यपरेण पित्रा। स यत्तन्तुं स विजानां योधुं समत्वान्यरुद्धावदाति। ययीं जिगेतदमृतस्य गोपा अपश्चरन् परो अन्ये नमस्यन्। अयं होता प्रथमः पश्य देवमिदं ज्योतिरमृतं मर्त्येषु। अयं सयज्ञे ध्रुवानिरतो मध्यस्तन्वा आवर्धमानः। ध्रुवं ज्योतिर्निहितं दृशयेकं मनोजविष्टं पदगस्वन्दः। विश्वे देवाः समानसस्तके दानेकं क्रतुमभिवियन्ति साधु। विमे कर्णापदयो विचक्षुर्वीदं ज्योतिर्हृदयाहि संयत्। विमे मनश्चरति दूराधेहिं सरिभक्ष्यामि किमुनो मानिष्ये। विश्वे देवाः नमस्यन्भिजानास्त्वामग्ने तमसिरस्थिवांसम्। वैश्वानरोऽवधूतयेन मर्त्योऽवधूतयेन। पुरो वो मन्त्रं दिव्यं सुवृत्तिं प्रायति यज्ञे अग्निमध्वरे दधिध्वम्। पुरमुक्थे विस्तयिनो विभावाश्वध्वराकारति जातवेदाः। तमुद्यमः पूर्वणीकोदरग्ने अग्निभिर्मनोषयिधानः। सोमं यमस्मै मम देव सूढं घृतं न शुचिमदयः पवन्ते। पीपाय सस्रवसामर्त्येषु यो अग्नये ददास विप्रमुक्थैः। चित्राभिस्तमोतिभिश्चित्रशोचर्व्रजस्य साता गोमतो दधाति। आयः पप्रौ जायमान उर्वीरूरेदृशा बाधा कृष्णाध्वा अध बहुजित्तमौर्ण्यायास्तिरः ददृशे पावकः। नूनश्चित्रम् पूर्वाजाभिरूती अग्नेरयम् मघवद्भ्यश्च देहि। ये राधसास्रवसाचात्यन्यान् सुवीर्येभिश्चाभिसन्ति जनान्। इमं यज्ञं च नोधा अग्नभुषण्यन्त आसानो जुगते हविष्मान्। भरद्वाजेषु गध्यस्य साधौ मदेव सरहिमा सुवीराः। यजस्वोदर्शितो जगीयानग्ने बाधो मरुतान्न प्रयुक्ति। आनो मित्रावरुणानासत्याद्या होत्राय पृथिवीव भृत्याः। त्वं होता मन्द्रतमो अद्रुगन्धर्देवो विदधावर्त्येषु। पावकया जुह्वा नीरासाग्नेयस्वतन्वा अन्तभस्वाम्। धन्या चिद्धित्वे धिषणावक्यप्रदेवाञ्जन्मगृणते यजध्यै। वेपिष्ठो अङ्गीरसां यद्धविप्रो मधुच्छन्दो भनादिरेव अविद्युतस्वागो विभावाग्नेयस्वरोदसीरुचि। आयुर्नयन्नमसा सुप्रजसम्पञ्चजनाः। वृन्दे हयन्नमसा परीरग्नामयामि सुघृतवती सुभृक्तिः। अन्यक्षसदने पृथिव्या अस्राय यज्ञः सूर्येण चक्षुः। सस्यानः पूर्वणीकोदर्देवेभिरग्ने अग्निभिरिधानः। राजस्सु नो सहसो वावसाना अतिस्रदेव बृहन्नाम्गाः। मध्ये होता दुरोणे बर्हिषौराणग्निस्तोदस्य रोदसी यजध्यै। अयं तसोनः सह धृता वा दूरात् सूर्यो न शोचिषा ददान। आयस्मिन् त्वे सुवागे जगद्रक्षद्राजन् समताये मनुजौः। रथस्तस्वतरुणो न जम्भो हव्या मघानि मानुषा यजध्यै। तेजिष्ठायस्या रतिर्वनेराट्तोतो अध्वन्नवृदसानो अद्यौत्। अद्रोघो नद्रविराजेतदित्मन्नमर्त्यो भर्तृपोषधीषु। स्वास्माकेभिरेतरीनसूनैरग्निष्टवेदमाजातवेदाः। ध्रुवन्नो कृत्वा नार्वोऽस्रः पितेव राजायज्ञैः। अधस्मास्य वनयन्ति भासो वृथा यद्दक्षदर्याति पृथ्वीम्। सद्यो यस्पन्द्रो विषितो धवीयाराट्। तत्त्वन्ना अर्वण्डिदाया विश्वेभिरग्ने अग्निभिर्धानः। वेषीराजो वियासि सदहीमा सुवीराः। त्वद्विश्वासु भगसौभगान्यग्ने वियन्ति वनिनो न भयाः। सृष्टिर्वाजो वृत्रतूर्ये दिवो वृष्टिरीर्यो रीतिमपा। त्वं भगो न आयिरत्रमिषे परिज्मे वक्षयसि दस्मवर्चाः। अग्ने मित्रो न बृहत ऋतस्यासि क्षत्ता वामस्य देवभूरेः। स सत्पतिः सवसाहन्ति वृत्रमग्ने विप्रो विपनेर्भक्तिवाजम्। यन्त्वं प्रचेतरितजातराजा सजोषानप्रापां हिनोषि। यस्ते सूनो सहसो गीर्भिरुक्थैर्यज्ञैर्मर्तो निशीतिं वेद्यानाट्। विश्वं सवेद प्रतिवारमग्ने धत्ते धान्या अम्बत्य देवसव्यैः। तानृभ्य आसौ स्रवसा सुवीराग्ने सूनो सहसः पुष्यसेधाः। कृणोषि यच्छवसा भूरि पश्वो वयो वृकायारये पद्मासो नो सहसो नो विहाया अग्ने तोकम् तनयम् वाजिनो दाः विश्वाभिर्गेर्भिरभिभूर्तिमस्याम् मदेम सदहीमाः सुवीराः अग्नायो मर्त्योदुबोधियम् जुजोषधीतिभिः वदन्नुषप्रपूर्यैषम् पुरीतावसे अग्निरिद्धिप्रेता अग्निर्वेधस्तमर्षिः अग्निम् होतारमीलते यज्ञेषु मनुषो विशाः नाराह्या अग्नेव ते स्पर्धन्ते रायो अर्यः पूर्वन्तो दस्यु मायवो व्रतैः सीक्षन्तो अव्रतम् अग्निरप्सावृदीषहम् वीरम् ददाति सत्पतिम् यश्चत्र सन्ति सवसः वोभिया अग्निर्हि विद्मनानितो देवो मर्तमुरुष्यति सहावायस्यावृतो रयिर्वाजेष्वृतः अच्छा नो मित्रमहो देवदेवानग्ने वोचः सुमतिम् रोदस्योः वीहि स्वस्तिम् सुक्षितिम् दिवो नृन्द्विषो अह्माम् सुचरितातरेम तातरेम तपावसातरेम इममूषु वो अतिथिमुषद्बुधम् विश्वासाम् विशाम् परिवृञ्जसे गिरा वेदिवो जनुषा कच्चिदा सुचिर्ज्योक्चिदग्निगर्भोजदच्युतम् मित्रम् नयम् सुधीतम् भृगवो दधर्वनस्पता वीर्यमूर्ध्वसोजिषम् सत्त्वम् सुप्रीतो वीरहं ये अद्भुतप्रशस्तिभिर्महयसे दिवे दिवे सत्त्वम् दक्षस्यावृको वृधे भूरण्यः परस्यान्तरस्य तरुषः राजसो नो सहसो मर्त्येष्वाचर्यच्छ वीरहं व्याय सप्रथो भरद्वाजाय सप्रथाः विधानम् वो अतिथिम् स्वर्णरमग्निम् गोदारम् मनुषस्वध्वरम् विप्रन्नद्युक्षवाचसं सुवृत्तिभिर्हव्यवाहमरतिम् देववृञ्जसे पावकयायश्चिदयम् जागृवाक्षामन्नृज उषसो न भानुनाः तूर्वन्नया मन्येतस्य नूरणायो घृणेन तदृशानो अजराः अग्निमग्निम् वः समिधादुवस्य प्रियम् प्रियम् वो अतिथिम् गृणीषुणि उपवो गीर्भिरमृतम् विवासत देवो देवेषु वनदेवार्यम् देवो देवेषु वनदेहि नोदुवाः समिद्धमग्निम् समिधा गिराग्रीणे शुचिम् पावकम् पुरो अध्वरे ध्रुवम् विब्रह्मोदारम् पुरुवारमद्रुहम् कविम् सुम्नैरीमहे जातवेदसम् दूतमग्ने अमृतम् युगे युगे हव्यवाहम् दधिरे पायुमीड्यम् देवासश्च मर्तासश्च जाग्रीभिम् विभुम् विश्वतिम् नमसा निषेदिरे विभूरन्नग्न उभया अनुव्रता दूतो देवानाम् रजसी समीयते यत्ते अग्निं सुमतिमा वृणीमहेधस्मानस्त्रिवरूथः शिवो भव तम् सुप्रतीकम् सुसुदृशम् स्वञ्चमविद्वांसमुविदृष्टारम् सपेम स यक्षद्विश्वा वयुनानि विद्वान् हव्यमग्निमृतेषु वोचत् तमग्ने वा श्रुतम् विवर्णयस्तानः सूरधीतिम् यज्ञस्य वानिशीतिम् बोधीतिम् वातमित्रेण क्षिशवसोतराजा त्वमग्ने मनुष्यतो निपाहि त्वमूनः सहसावन्नमद्यात् सन्त्वाध्वस्मन्वदभ्येदुपाधः संरयस्त्रीगजाय्यः सहस्री अग्निर्होता गृहपतिः स राजा विश्वा वेदजनीमा जातवेदाः देवानामुदयो मर्त्यानां यजिष्ठः स प्रयजतामृता वा आग्नेयदद्य विशो अध्वरस्य होतः पावकशोचे वेष्मं हि यज्वा। ऋताय जासि महिना वियद्भूर्हव्या वहयविष्ठजाते अद्य अभिप्रयां सुसुधीता निहीक्षो नित्वा दधीत रोदसी यजध्यै। अवानो मघवन्वाजसातावग्ने विश्वानि दुरितातरेम तातरेम तवावसातरेम। अग्ने विश्वे विश्वनीकदेवैरूर्णावन्तम् प्रथमस्यीदयोनिम् कुलायिनम् घृतवन्तम् पन्तमित्रे यज्ञन्न जयजमानाय साधु। इममुद्यमथर्ववदग्निम् मन्थन्ति वेधसाः यमम् कूयन्तमानायन्नमूलम् स्याव्याभ्यः जनिष्वा देववीरये सर्वदा स्वस्तये। आदेवान् वक्ष्यमृतान् कृतावृधो यज्ञम् देवेषु विस्पृशः। वयमुत्वा गृहपते जनानामग्ने अकर्म समिधा बृहन्तम्। अस्तूरिणो गार्हवत्यानि सन्तु दिग्वेन नस्तेजसा संसीसाधि। त्वमग्ने यज्ञानाम् होता विश्वेषाम् हितः देवेभिर्मानुषे जने। स नो मन्द्राभिरध्वरे जिह्वाभिर्यजामहः आदेवान् वक्षियक्षी च। वेत्था हि वेधो अध्वनः पथश्च देवाञ्जसा। अग्ने यज्ञेषु सुक्रतो स्वामीले अधद्विता भरतो वाजिभिः सुरम्। ईजे यज्ञेषु यज्ञियम् त्वमिमा वार्या पुरुदिवो दासाय सुन्वते। भरद्वाजाय दासुषे त्वम् दूतो अमर्त्यावाहादैव्यञ्जनम् शृण्वन् विप्रस्य दुष्टतिम् त्वामग्ने स्वाध्यो वर्तासो देववीतये यज्ञेषु देवमीलते। तव प्रयक्षिसंसृजमुदक्रतुम् सुदानवः विश्वे जुषन्त कामिनाः। त्वम् होतामनर्हितो वह्निरासाविदुष्करः अग्ने यक्षि दिवो विशाः। अग्नायाहि वीतये गृणानो हव्यदादये। निहोता सत्सि बर्हिषि तन्त्वा समिद्भिरञ्जिरो घृतेन वर्धयामसि। गृहच्छोचाय विष्ट्य स नः पृथुस्रवायमच्छा देव विवाससि। जृहदग्ने सुवीर्यम् त्वामग्ने पुष्करादद्यथर्वाणि रमन्तर मूर्ध्नो विश्वस्य वाघताः। समुत्पादध्यम् गृहिः पुत्रयीधे अथर्वणः वृत्रहणम् पुरन्दरम्। समुत्वा पाथ्यो विषासमीधे दस्युहन्तमम् धनञ्जयम् रणे रणे। ये ह्यूषुप्रवाणिजेऽग्न इच्छेतरागिराः येभिर्वर्धास इन्दुभिः। यत्र क्व च ते मनो दक्षम् दधस उत्तरम् तत्रासदः कृणवसे। न हि ते पूर्तमक्षिपद्भुवन् देवानाम् वसो असाधुवो वनवसे। आग्निरागामि भारतो वृत्रः पूरुचेतनः दिवो दासस्य सत्त्वादिः। सखिविश्वादिमार्थिवालिन्द्रासम् महित्वना अन्वन्नपातो अस्त्रेतः। सः प्रत्नमन्नवीयसाग्ने द्युम्नेन संयता बृहद्दन्थभानुना। प्रवस्राजो अग्नये स्तोमम् यज्ञम् च धृष्ट्या अर्चकाय च वेधसे। स हि यो मानुषायुगासीदद्धोता कविक्रतुः दूतश्च हव्यवाहनः। राजानासुजमृदादित्यान् मारुतङ्गणम् वसो यक्षीह रोदसी। वस्वीते अग्ने सन्दृष्टिर्षयते मर्त्याय ऊर्जो नपादमृतस्य क्रत्वादा अस्तु श्रेष्ठोऽद्यत्वा वन्वन् सुरेक्णाः। वर्त आनासतु व्यक्तिम्। ते ते अग्ने त्वोता इषयन्तो विश्वमायुः। तरन्तो अर्यो अरातीर्वन्वन्तो अर्यो अरातीः। अग्निस्तिग्मेन शोचिषाया सद्विस्वन्या अत्रिणम्। अग्निर्नो वलते रयिम् सुवीरं रयिमाभरजातवेदो विचर्षणे। जहि रक्षांसि सुक्रतो तन्नः पाह्यंहसो जातवेदो अघायतः। रक्षा नो ब्रह्मणस्करे यो नो अग्ने दुरेवामर्तो वधाय दाशति। तस्मान्नः पाह्यंहसः त्वं तं देव जिह्वया परिबाधस्व दुष्कृतम्। मर्तो यो नो जिघांसति भरद्वाजाय सप्रथः शर्म यच्छ सहन्त्य। अग्ने वरेण्यं वसु अग्निर्वृत्राणि जङ्घनद्रविणस्युर्विपन्यया। समिद्धः शुक्र आहूतः गर्भे मातुः पितुः पिता विद्युदानो अक्षरे। सीदन् मृतस्य योनिमा ब्रह्म प्रजापदाभरजातवेदो विचर्षणे। अग्ने यद्दीदयद्दिवि उपत्वा रण्वसंरसंप्रयस्वन्तः सहस्कृत। अग्ने सृज्महे गिराः उपच्छायामि वघृणे रगन्वसम्मदे भयम्। अग्ने हिरण्यसंरसः यमुग्रजीव सर्जः दिग्मशृङ्गो न वंसकः। अग्ने पुरोरुरोजीथ आयं हस्तेन खादिनं शिशुं जातं न बिभ्रति। दिशामग्निं स्वध्वरम् प्रदेवं देववीतये भरतावसुवित्तमम्। आस्वेयो नौ निषीदतु आजातं जातवेदसि प्रियं सीतातिथिम्। स्योनागृहपतिम् अग्ने युक्ष्वाहि एतवा स्वासो देव साधवाः। हरं वहन्ति मन्यवे अच्छा नो याह्यावहाभिप्रियांसि वीतये। आदेवान् सोमपीतये उदग्ने भारतद्युमदजस्रेण दविद्युदत्। शोचा विभाह्यजर द्वितीयो देवं वर्तोदुपस्येदग्निमीरीताध्वरे हविष्मान्। होतारं सत्ययजं रोदस्योरुत्तानहस्तो नमसा विवासेत्। आते अग्निर्चा हविर्हृदा तष्टं भरामसि। ते ते भवन्तोक्षणऋषभासो वसा उत। अग्निं देवासो अग्रियविन्धते वृत्रहन्तमम्। येनावसोऽन्याभृता दृढा रक्षांसि वाजिना। भद्रं नो अपि वातयमनाः। ओ हरिः ओ। पिबा सोममभियमुग्रदर्धपूर्वं मही गृणान इन्द्र। प्रियो धृष्णोऽवधीषो वज्रहस्तविश्वा वृत्रममित्रियासवोभिः। सयीं पाहि यर्जीषीतरुत्रो यस्य प्रमान् योगोऽत्रभृद्वज्रभृद्यो हरिष्टाः स इन्द्रजिताम् देवा पाहि प्रत्नसामन्ददुत्वासिद्धिब्रह्मवावृधस्वोतगीर्भिः। आविः सूर्यं कृणुहि बीभिरो जहि शत्रून् ग्रभिगायिन्द्रवृन्धि। ते त्वामदा बृहदिन्द्रस्वधाम इमे भीतावुक्षयन्तद्युमन्तम्। महामनूनं तपसं विभूतिं मत्सरासो जर्हृणन्तप्रदाहम्। येभिः सूर्यमुषसं मन्दसारो वासयोपदृढानि चक्रत्। महामतिं परिगायिन्द्रसन्तं नुत्थाच्युतं सदसस्परि स्वात्। तव क्रत्वा तव दद्धंसनाभिरामासु पक्वं सत्यानि दीघः। और्णोदुरमुस्रियाभ्यो विदृढो दूर्वाद्गासृजो अङ्गिरस्वान्। वप्राधक्षां महिलं सोऽव्यूर्वीमुपद्यामृष्टो बृहदिन्द्रस्तभाजः। अधारयो रोदसी देवपुत्रे प्रत्ने मातरा यह्वीरुदस्य। अधत्वा विश्वे पुर इन्द्रदेवायेकं तपसं दधिरे वराय। अदेवो यदभ्यौहिष्टदेवान् सर्षाता वृणत इन्द्रमत्र। अधद्यौश्चित्ते अपदानुवज्राद्विदानामध्ययथा स्वस्य मन्योः। अयं यदिन्द्रो अभ्योहदानं निचिद्विश्वायुः सयसे जघान। अधत्वष्टा ते महमुग्रवज्रं सहस्राभृत्यं ववृतच्छताश्रिम्। निकाममनमनसंयेन नवन्तमहिंसं वीडगृजीषिन्। वर्धान्यं विश्वे मरुतः सजोषाः पदच्छतं महिषाङ्गिन्द्रभ्यम्। पूरा विष्णुस्त्रीणि धामन् वृत्रहणं मदिरमं सुमस्मै। आक्षोदो मही मृगं नदीनां परिष्ठितमसृजमूर्मिमपाम्। तासामनुः प्रपद इन्द्रपन्थां प्रार्दयो नीचीरपसः समुद्रम्। एवाता विश्वाजगृभां समिन्द्रं महामुग्रमजुर्यं सहोदाम्। वीरं त्वा स्वायुधं सुभद्रमा ब्रह्मणव्यमवसेव वृत्यात्। स नो वाजायस्रवस इषे च राये धेहि द्युमत इन्द्रविप्रान्। भरद्वाजे नृपत इन्द्रसूरीं दिविजस्मै धिवार्येण इन्द्र। अयावाजं देवहीतं सने मम देव सतहीमाः सुवीराः। तमुष्टुहियो अभिभूत्योजावन्मन्नवादः पुरुहूत इन्द्राः। अषाढमुग्रं सहमानमाभिर्गेर्भिर्मद्धवृषभं चर्षणीनाम्। स युध्मः सत्त्वा खजगत्समद्वादुविं रक्षो नादनुमां बृहद्रेणुश्च वनो मानुषीणामेकः कृष्टीनामभवत्सहावा। त्वं हनुत्यतमायोदस्योऽम्रेकः कृष्टीरवनोरार्याय। अस्ति स्विन्नुवीर्या अन्तत्त इन्द्रणस्वीदस्ति तदृदुधा विवोचः। स जिद्भिते द्विजातस्य मन्ये सहस्रहिष्टसुरस्य उग्रमुग्रस्य तमसस्तवीयोरध्रस्य रध्रतुरो बभूव। तन्नः प्रत्रं सख्यमस्तु युष्मे इच्छावदद्भिर्बलमङ्गीरोभिः। अन्नच्युतच्युतस्मेकयन्तवृणोः पुरो विदुरो अस्य विश्वाः। स हि देविर्हव्यो अस्त्युग्रयीशानकर्महतिव्रतसूर्ये। स चोकसा तातनये स वज्रीवीरन्तसाय्यो अभवत्समत्सु। समज्मनाजनी ममानूषाणाममत्येन नाम्नातिप्रसस्रे। सद्युम्नेन ससवसोतराजा स वीर्येण नृतमः समोकाः। स यो न मुहेन मिथोजनो भूत्सुमन्तु नामासुमूरिं धुनिं च। वृणक्तिप्रं सम्भारं दुष्टमिन्द्रः पुराञ्चौत्राय स यथा यनूचित्। उदावतात्वक्षसा पन्यसा च वृत्रहत्याय रथमिन्द्रतिष्ठ। ध्यष्टवज्रं रत्ता दक्षिणत्राभिप्रमन्दपुरत्रमायाः। अग्निर्न दुष्टं वनमिन्द्रहेतीरक्षो निरक्षसनिर्न भीमा। गम्भीरया ऋष्वयायोरुरोजाध्वालयद्दुरिता दम्भयच्च। आसहस्रं पतिभिरिन्द्रराजानुविद्युम्नतु विवाजेभिरर्वाक्। याहि सूनो सहसो यस्य नूचितदेव ईशे पुरुहूतयोतोः। क्रतु विद्युम्नस्य स्थवीरस्य घृष्वेर्दिवोररप्से महिमा पृथिव्याः। नास्य शत्रुर्न प्रतिमानमस्ति न प्रतिष्ठिः पूर्वायस्य सह्योः। तदत्ते अद्याकरणं कृतं भो त्वत्संयदायुमतिथिग्वमस्मै। पुरो सहस्राणि शिशा अभिक्षामुत्तूर्वयानं धृषतानि नेथ। अनत्वाहिघ्ने अध देव देवा मदन् विश्वे कवितमं कवीनाम्। करो यत्र वरिवो बाधिताय दिवे जनाय तन्वे गृणानः। अनद्या वा पृथिवी तत्तवोजोमत्याजिहत इन्द्रदेवाः। कृष्वाकृत्नो अकृतं यत्ते अस्त्युक्थं नवीयोजनयस्व यज्ञैः। इन्द्रो नृपदाचर्षणिप्राबुदद्युबर्हा अमिनस्तवोभिः। अस्मद्र्यग्वावृधे वीर्यायोरुः पृथः सुकृतः कर्तृभिर्भूत्। इन्द्रमेव धिषणा सातयेधा बृहन्तमिष्वमजरं युवानम्। अषाढेन सपसा सुषुवांसं सद्यश्चिद्यो वा वृधे असामि। पृथुकरस्ना बहुलागभस्तीरस्मद्या अक्षं श्रवांसि। यूथेव पश्वः पशुपादमूना अस्माकिन्द्राभ्यावृत्स्वायौ। तं वैन्द्रं तदिनमस्य साकैरिह नूनं वा जयन्तो हुवेम। यथा चित्पूर्वे जरितार आसुरणेद्या अनवद्या अरिष्टाः। धृतव्रतो धनदा सोमवृद्धस्य हि वामस्य वसूनः पुरुक्षुः। सञ्जग्निरेवत्या आरायो अस्मान् समुद्रेण सिन्धवो यादमानाः। सनिष्ठं नाभरसूरसमभोजिष्ठमोजो अभिभूतमुग्रम्। विश्वाद्युम्ना विष्ण्यामानुषाणामस्मभ्यं दाहरिवो मादयध्यै। यस्ते मदः प्रतनागारवृद्धयेन्द्रतं नाभरसूषुवांसम्। येन लोकस्य तनयस्य धातौ मं सीमहि जिगीवां तस्तोताः। आनो भरमृडनं जुष्मामिन्द्रधनस्पृतं सुषुवांसं सुदक्षम्। येन वंसामृतनादुदत्रोऽन्तभोतिभिरुतजामीरुतजामीन्। आते सुष्मो वृषभयेतु पश्चादोत्तरादधरादा पुरस्तात्। आविश्वतो अभिसमे त्वर्वागिन्द्रद्युम्नं स्वर्वद्धेह्यस्मे। नृपत्त इन्द्रनृतमाभिरूचीमं सीमहि वामं श्रोमदेभिः। ईक्षेव उभयस्य राजन्धारत्नं महि स्थूरं बृहन्तम्। मरुत्तं तं वृषभं वा वृधानमकवारिं दिव्यं सातमिन्द्रम्। विश्वासाहमवसे नूतनायोग्रं सहोदाविहतं भूवेम। जलं वज्रन्महि जन्मन्यमानमेभ्यो नृभ्यो रन्धयायेष्वस्मि। अदाहित्वा पृथिव्यां सूरदातौ हवामहे गोष्वप्सु। वयं येभिः पूर्वभूतसख्यैः शत्रोरुत्तरयिष्याम। घ्नन्तो वृत्राण्युभयानि शूरराजामदेव बृहदात्मोदाः। यौर्नयिन्द्राभिभूमार्यस्तस्थौ रयः सवसा वृत्सुजनान्। तन्नः सहस्रभरमुर्वरासां दद्धिसो नो सहसो वृत्रम्। दिवो न तुभ्यमन्विन्द्रभत्रा सूर्यं देवेभिर्धायि विश्वम्। अयं यद्रत्नमपोपवृवान् संहन्वेजेषन् विष्णुनासदानः। तूर्वन्नो जीयान् तवसस्तवीयान् कृतब्रह्मेन्द्रो वृद्धमाहाः। राजा भवन्मधुरः सोम्यस्य विश्वासां यत्पुरां दत्तुमावत्। शतैरभद्रन् प्रणय इन्द्रात्रदसोदये कवयेर्कसातौ। वधैः शुष्णस्यानुरस्य मायाः पित्वो नारीरेचीत् किञ्चन महोद्रुहो अपविश्वायुधायिभद्रस्य यत्पददेवाधिरुष्णाः। पुरुषसरसंसारधये करिन्द्रः कुत्साय सूर्यस्य भातौ।